गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम ओम ओम। ते देवाश्च असुराश्च प्रजापतिशरीरस्थाः येषु लोकेषु निमित्तभूतेषु स्वाभाविकेतरकर्मज्ञानसाध्येषु। तद्वाक्यम् अवगतम्। निमित्तभूतेषु निमित्तमित्युक्ते तदर्थम् इति। निमित्तमिति चतुर्थी अर्थः। लोकार्थः लोकप्राप्त्यर्थम् इति। स्वाभाविककर्मज्ञानं तद् इतर शास्त्रीयकर्मज्ञानसाध्येषु ಅಂದರೆ स्वाभाविककर्मज्ञानसाध्यो लोकः शास्त्रीयकर्मज्ञानसाध्यो लोकः। एवं एतादृशलोके लोकार्थं द्विविधलोकार्थं ते अस्पर्धन्त। ते स्पर्धां कृतवन्तः इत्युक्ते स्पर्धानामका इति भाष्यकारैरुच्यते। देवानां च असुराणां च वृत्त्युद्भवाभिभवौ स्पर्धा। देवानां वृत्तिः असुराणां वृत्तिः। देववृत्तिः मनसि इयं स्पर्धा देवाः असुराः इति द्विविधः। अस्माकं शास्त्रेषु सर्वोपि अर्थाः त्रिविधा भवन्ति, आदिभौतिक आदिदैविक आध्यात्मिक। अयं तु आध्यात्मिकार्थः अत्र दीयते क्रियते। देवाश्च असुराश्च एकस्मिन्नेव मनुष्ये सन्ति। यत्र दैविकवृत्तिरुद्भवति दैववृत्तिरुद्भवति स देवानां जय स एव उच्यते भाष्यकारेण। अत्र पश्चात् देवानां च असुराणां च वृत्त्युद्भव अभिभवौ। एकस्य वृत्तिः उद्भवति अन्यस्य वृत्तिः अभिभूयते। अभिभूयते इत्युक्ते अपकर्षः क्रियते इत्यर्थः। अपकर्षः अभिभवः इति अडगिसुवदु। अभिभवः इति अपकर्षः। सो वृत्त्युद्भव अभिभवौ स्पर्धा। आसुरवृत्तिः दैववृत्तिः। यदा दैववृत्तिः उत्पद्यते मनसि आसुरवृत्तिः अभिभूयते। यदा आसुरवृत्तिः रागद्वेषादि अहङ्कारादिवृत्तिः उद्भवति मनसि सात्विकसज्जनवृत्तिः अभिभूयते। एवं एकः अन्यस्य एका वृत्तिः अन्यवृत्तिं यदा अभिभवति सा स्पर्धा उच्यते। ಅಂದರೆ परस्पर अभिभवनाय य प्रयत्नः सः स्पर्धा उच्यते। अस्पर्धन्त नौ कदाचित् तदेव तत् स्पर्धा कीदृशी भवति इति विस्तरेण वर्णयति भाष्यकारः। कदाचित् शास्त्रजनितकर्मज्ञानभावनारूपवृत्तिः प्राणानाम् उद्भवति। प्राणानाम् इति इन्द्रियाणाम्। मनसां च इन्द्रियमनसां कदाचित् एवं भवति। शास्त्रजनितकर्मज्ञानभावनारूप शास्त्रजनितकर्मज्ञानಗಳ ಭಾವನಾರೂಪ ವೃತ್ತಿः। ಭಾವನಾ ಇತ್ಯುಕ್ತೆ ಸಂಸ್ಕಾರರೂಪ। तादृशवृत्तिः कदाचित् प्राणानाम् इन्द्रियाणाम् उद्भवति। यदा च उद्भवति यदा एवं शास्त्रजनितज्ञानं शास्त्रजनितकर्म उद्भवति अस्मद् मनसि तदा दृष्टप्रयोजन प्रत्यक्षानुमानभावनारूपा तेषामेव प्राणानां वृत्तिः आसुरी अभिभूयते। यदा मनसि सात्विकबुद्धिः शास्त्रजनितकर्म शास्त्रजनितज्ञानं शास्त्रजनितज्ञानस्य संस्कारः कर्मणः संस्कारः उद्भवति तदा किं भवति? दृष्टप्रयोजन लौकिके अदे आसुरी प्रवृत्ति प्रत्यक्ष अनुमान भावना रूप। प्रत्यक्ष भावना संस्कारः प्रत्यक्षस्यैव भावना रूप अनुमानस्यैव भावना रूप। तादृश तेषामेव प्राणानां वृत्तिः आसुरी वृत्तिः अभिभूयते। ಅಂದರೆ ಆಸುರ ಬುದ್ಧಿಂ ಪರಿತ್ಯಜ್ಯ ಸಾತ್ವಿಕವೃತ್ತಿः मनसि ಪ್ರಾದುರ್ಭವತಿ ತದಾನುಗುಣ್ಯೇನ ಪ್ರವರ್ತತೆ। ಸಹ ದೇವಾನಾಂ ಜಯಃ असुराणां पराजयः इति एकस्मिन्नेव पुरुषे मनसि यदा सात्विकबुद्धिः उदेति
तदा देवानां जयः राजसतामसबुद्धिरुदेति तदा असुराणां जयः अथवा असुराणां पराजयः अत्र यदा देवाः जयन्ति असुराः पराजीयन्ते तद्विपर्ययेण कदाचित् तद्विपर्ययेण देवानां वृत्तिः अभिभूयते सात्विकवृत्तिः अभिभूयते आसुर्याः उद्भवः आसुर्याः आसुरी वृत्तेः अद् स्त्रीलिङ्गशब्दः आसुर्याः वृत्तेः उद्भवः आसुरी वृत्तिः यदा उद्भवति मनसि सात्विकवृत्तिः विनश्यति अभिभूयते अपकृष्यते शिथिली भवति दुर्बली भवति एवमिति एवं सः असुराणां जयः देवानां पराजयः अयं देवासुरस्पर्धा एकस्मिन् पुरुषे भवति समाजे अपि भवति समाजे अपि यदा सज्जनानां वृत्तिः प्रादुर्भवति सज्जनाः बलीयांसो भवन्ति तदा किं भवति असुरान् पराजित्य धर्मः एव प्रवर्धते लोके यदा असुरजनाः आधिक्येन भवन्ति सात्विकाः न्यूना भवन्ति तदा किं भवति समाजे असुराणां जयः देवानां पराजयः सज्जनानां धार्मिकानां पराजयः अधार्मिकानां जयः समाजेपि तथैव भवति यथा एकस्मिन् पुरुषे तथैव समाजेपि एषा देवानां जये धर्मभूयस्त्वात् उत्कर्षः अत्र पश्यामः यत्र देवानां जयो भवति तदा धर्मभूयस्त्वं भवति भूयस्त्वम् इत्युक्ते आधिक्यं धर्मभूयस्त्वं धर्मस्य आधिक्यात् उत्कर्षः धर्मभूयस्त्वात् उत्कर्षो भवति उत्कर्षः इत्युक्ते यदा मनुष्ये दैवी सम्पत् बुद्धिः दैवी प्रवृत्तिः आधिक्येन भवति तदा किं भवति तस्य उत्कर्षो भवति उत्कर्षः इत्युक्ते उत्कर्षप्राप्तिः कियत्पर्यन्तम् आप्रजापतित्वप्राप्तेः आदौ पुण्यबलेन यदा धर्मम् आचरति पुण्यबलं जायते पुण्यं जायते तत् पुण्यबलेन का प्राप्तिर्भवति उत्तमजन्म आदौ मनुष्यजन्मन्येव उत्तममनुष्यजन्म अथवा पितृलोकप्राप्तिः अथवा स्वर्गप्राप्तिः इतोपि अधिकपुण्येन स्वर्गप्राप्तिः इतोपि अधिकपुण्येन प्रजापतित्व ब्रह्मलोकप्राप्तिपर्यन्तं यथा यथा पुण्यं वर्धते तथा तथा उपरितनलोकं प्राप्नोति उपरितनं ततोपि उपरि एवं कियत्पर्यन्तम् आप्रजापतित्वप्राप्तिः यदा दैवबुद्धिः दैवी संस्कृतिः दैवी भावना दैवी प्रवृत्तिः उद्भवति मनसि तदा धर्मभूयस्त्वात् इत्युक्ते पुण्यभूयस्त्वात् पुण्यस्य आधिक्यात् देवानां जये धर्ममाचरति तेन पुण्यम् आधिक्येन सम्पादयति तत्फलम् उत्कर्षः इत्युक्ते उत्कृष्टलोकप्राप्तिः उत्कृष्टजन्म उत्कृष्टलोकः कियत्पर्यन्तं ब्रह्मलोकपर्यन्तं प्राप्तिर्भवति अथवा असुरजये यदा असुरबुद्धिः अधार्मिकबुद्धिः मनुष्ये वर्धते तदा अधर्मभूयस्त्वात् अधर्ममिति पापभूयस्त्वं पापम् आधिक्येन भवति तेन पापस्य आधिक्यात् अपकर्षो भवति अपकर्षो इत्युक्ते मनुष्यस्थानात् ततोपि अधस्थनस्थानं प्राप्नोति मनुष्यजन्मन्येव अधोजन्म प्राप्नोति शूद्रजन्म चण्डालजन्म अथवा यत्र कुत्रापि दरिद्रो भवति संस्कारहीनो भवति भ्रष्टः दुष्टौ भवति दुष्टः भ्रष्टः पापीयान् भवति मनुष्यजन्मन्यपि यदा पापीजन्म भवति पापीयजन्मः दुःखम् अनुभवति क्लेशम् अनुभवति इतोपि पापम् आधिक्येन आचरति अत एव अधर्मभूयस्त्वात् अपकर्षः मनुष्येषु एव अधस्तनजन्म जगन्यजन्म नीचजन्म जगन्य नीच जन्म अथवा पशुपक्षादिजन्म नरकजन्म नरकलोकप्राप्तिः अतएव आस्थावरत्वप्राप्तिः स्थावरमिति वृक्षम् स्थावरान्त अधोगतिः इयम् अधोगतिः एवं पापबाहुल्यात् अधर्मभूयस्त्वम् इत्युक्ते पापबाहुल्यं
పాపబాహుల్యాత్ అధోగతి, పుణ్యబాహుల్యాత్ ఊర్ధ్వగతి. ఏవం ఉభయసామ్యే న అత్యంత దుష్టః న అత్యంత సజ్జనః, న పాపాధిక్యం న పుణ్యాధిక్యం, కింటు మధ్యమం భవతి. తస్య మనుష్యత్వ ప్రాప్తి. మనుష్యజన్మ మధ్యమజన్మ, మనుష్యజన్మ మధ్యమజన్మ. తత్ నపుంసకలింగమేవ, విసర్గో న భవతి. మనుష్యజన్మ మధ్యమజన్మ. నపు అంటే పుణ్యపాపయో సామ్యాత్, న పుణ్యమాధిక్యేన న పాపమాధిక్యేన కింటు ఉభయో సామ్యాత్ మనుష్యజన్మ ప్రాప్నోతి. అతేవ మనుష్యజన్మని సదా సుఖాని ఏవ న భవంతి, ఉభయమపి మిశ్రితమేవ భవతి. సర్వేషాం పశ్య సుఖం దుఃఖం, సుఖం దుఃఖం, మానం అపమానం, దరిద్రత ధనం, ఏతదపి ఉభయమపి మిశ్రితమేవ భవతి. సదా ఏకరూపం న కదాచిదేవ భవతి విరళతయా. తదా పుణ్యాధిక్యాత్ తస్య మనుష్యజన్మన్యేవ ఉత్కృష్టజన్మ, మనుష్యజన్మన్యేవ ఉత్కృష్టజన్మ, కదాచిదేవ పుణ్యవిశేషాత్ భవతి. పాపవిశేషాత్ మనుష్యజన్మన్యపి అధోజన్మ భవతి. అధస్తన మనుష్యః, జగన్య మనుష్యః, నీచ మనుష్యజన్మాపి భవతి. అతేవ మనుష్యలోకం ఉభయవిధం, కర్మార్థం పునః భోగార్థం. మనుష్యజన్మని కర్మాపి అస్తి, భోగోపి అస్తి. పూర్వకర్మానుగుణ్యేన తజ్జన్మ తాదృశజన్మ భవతి యత్ర సుఖాధికం లభ్యతే, సుఖం వా దుఃఖం వా. పునః నూతనకర్మ సంపాదనాయ అత్ర అవకాశో అస్తి. మనుష్యజన్మని నూతనకర్మ సంపాదనాయ అపి అవకాశో అస్తి. అత ఏవ ఏతత్ కర్మభూమి భోగభూమిశ్చ, కింటు ప్రధానతయా కర్మభూమి. అత ఏవ మనుష్యజన్మ కర్మభూమిత్వేనైవ, కర్మలోక భూమి ఇత్యుక్తే లోకः, కర్మలోకత్వేనైవ పరిగణ్య కర్మార్థమేవ ఉపయుంజీత. అన్యలోకాः భోగలోకాः ఇత్యుక్తే. కుత ఇత్యుక్తే తత్ర కర్మ ఆచరితుం న శక్యతే, నావకాశः. మనుష్యజన్మన్యేవ అవకాశः. అత ఏవ మనుష్యజన్మస్య దురుపయోగం అకృత్వా కర్మార్థమేవ ప్రయుంజీత. కర్మ ఇత్యుక్తే నూతన పుణ్య సంపాదనాయ. తత్రాపి భారతదేశం కర్మభూమి ఉచ్యతే. పూర్వం ప్రవచనేషు భారతదేశం కర్మభూమి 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 ఇది అసకృత్ ప్రవచనేషు ఉచ్యతే. ఏషు దినేషు కర్మభూమి ఇది నష్టం, తత్ న కశ్చన బ్రూతే. ఆధునికానాం ప్రవచనం శృణు. పూర్వకాలే భారతదేశం కర్మభూమి, కర్మ ఇత్యుక్తే శాస్త్రోక్త కర్మభూమి. వైదేశికలోకాः, విదేశాः కేవలం భోగభూమయः. భోగభూమయः ఇత్యుక్తే అర్థకామ ఏవ ప్రధానः. తేషాం భోగ ఏవ ప్రధానः, పుణ్యసంపాదనం నాస్తి. భారతదేశం వర్ణాశ్రమానుగుణ్యేన సర్వేపి కర్మాచరణే రతాः భవంతి. భోగం కించిత్ అల్పం, భోగమల్పం కృత్వా పుణ్యసంపాదనే ఏవ రతాः. వర్ణవ్యవస్థ కిమర్థం? ధర్మాచరణాయ. వర్ణవ్యవస్థ కిమర్థమిత్యుక్తే నతు భోగాయ. యదా భోగः ఏవ ప్రధానం భవతి వర్ణవ్యవస్థా దోషः, వర్ణవ్యవస్థా సదోషా దృశ్యతే. కుతః? అస్మాకం భోగో నాస్తి, అస్మాకం ధనం నాస్తి, అస్మాకం తన్నాస్తి, ఏతన్నాస్తి, తన్నాస్తి, ఏతన్నాస్తి ఇది ఉచ్యతే. కిమర్థం? అస్మాకం భోగమిచ్చామः. యదా భోగదృష్ట్యా దృశ్యతే వర్ణవ్యవస్థాయాం సర్వేపి దోషాः దృశ్యంతే. ఆధునికానాం కృతే వర్ణవ్యవస్థ అత్యంత నీచ వ్యవస్థ దృశ్యతే. ఇక అధునా కేచన వదంతి వర్ణవ్యవస్థ ఏవ నాసీత్, యో యదిచ్చతి తత్కరోతి స ఏవ వర్ణః, యో యత్ కర్తుమిచ్చతి అథవా కర్తుం సమర్థో భవతి స వర్ణః. పరిపాలనం కర్తుం శక్నోతి స రాజా, వేదం పఠితుం శక్నోతి స బ్రాహ్మణ. యః కశ్చన జన్మ నాస్తి, కుటుంబం నాస్తి, జన్మ వా కుటుంబ బ్యాక్గ్రౌండ్ ಅಂದರೆ ತಮ್ಮ ಮಾತಾಪಿತೃ ಕುಟುಂಬಂ ವಾ ಅಂದರೆ ಯತ್ರ ಜಾತಃ ವಂಶಾದಿಕಂ ವಾ ನ ದ್ರಷ್ಟವ್ಯಂ, ಯತ್ ಕರ್ಮ ಕರ್ತುಂ ಸಮರ್ಥಃ ಸ ಏವ ವರ್ಣಃ ಇತಿ. ಕಿಂತು ಅತ್ರ ಕರ್ಮ ಇತಿ ಉಚ್ಯತೆ ಯೋ ಸೊ ವೇದಂ ಪಠಿತುಮಿಚ್ಛತಿ ಸ ಬ್ರಾಹ್ಮಣ ಇತಿ. ವೇದಂ ಪಠಿತ್ವಾ ಕಿಂ ಕರೋತಿ? ಕಿಮರ್ಥಂ ಪಠತಿ? ಸಂಪಾದನಾಯ ಅಲ್ಲವೇ? ನೀವು ಕಿಮರ್ಥಂ ಬ್ರಾಹ್ಮಣೋ ಭವಿತುಮಿಚ್ಛತಿ? ಸಂಪಾದನಾಯ. ಲೋಕೆ ಕಿಮಪಿ ಕೀರ್ತಿ ಸಂಪಾದನಾಯ, ಧನ ಸಂಪಾದನಾಯ. ಬಟ್ ಧನ ಸಂಪಾದನಾರ್ಥಂ ವರ್ಣೋ ನಾಸ್ತಿ. ವರ್ಣಸ್ತು ಶಾಸ್ತ್ರೋಕ್ತಕರ್ಮಣಾಂ ಆಚರಣಾಯ, ಶಾಸ್ತ್ರೋಕ್ತಕರ್ಮಣಾಂ ಆಚರಣಾಯ ಅಥವಾ ಭೋಗಾಯ. ಅಧಿಕಾರಃ ಧನಂ ಭೋಗಃ, ಅಧಿಕಾರಃ ಧನಂ ಭೋಗಃ, ಏತತ್ತು ಫಲಮೇವ.
किन्तु वर्णव्यवस्था धर्मार्थं कर्मार्थं यदा मूललक्ष्यं लक्ष्यमित्युक्ते मूलप्रधानकारणं मूललक्ष्यमेव नष्टं वर्णव्यवस्थायां सर्वेपि दोषाः दृश्यन्ते। वर्णव्यवस्था किमर्थं दृश्यते आधुनिकजनैः? वर्णव्यवस्थायाः मूललक्ष्यं तु धर्माचरणेन पुण्यं लभ्यते, तेन सद्गतिः प्राप्यते। सद्गतिरित्युक्ते मनुष्यजन्मन्येव उत्तमगतिः अथवा स्वर्गादिप्राप्तिः। धर्मार्थं वर्णव्यवस्था धर्मार्थं। धर्म कुत्र? शास्त्र आज्ञया करोति, स्वकीय रागद्वेषाभ्यां प्रेरितो न करोति। इदं कर्म आचरामि इति केन प्रमाणेन कथं निश्चिनोति? इदं कर्म कर्तव्यम्, इयं वृत्तिः अवलम्बितव्या स्वीकर्तव्या इति केन प्रमाणेन? स्वकीय रागद्वेषेण। यदि रागद्वेषेणैव धर्मं निश्चिनोति, कर्म निश्चिनोति, वृत्तिं निश्चिनोति, तत्र धर्म एव नास्ति। तत्र धर्म एव नास्ति। धर्मः शास्त्राज्ञया करोति, तत्रैव धर्मः। गुरोराज्ञा शास्त्रस्य आज्ञां विनयेन स्वीकरोति, तत्रैव धर्मः अस्ति। विनयो अस्ति, विनयः एव धर्मः। अभिमानं धर्मो न भवति। अभिमानेन कर्म करोमि, अहम् एतदिच्छामि अत एव करोमि। स्वाभिमानं वृत्तिं स्वीकरोति, स्वाभिमानं कर्म आचरति चेत् तदेव पापं, तत्र पुण्यं नास्ति। शास्त्रोक्ततया करोति चेत् पुण्यं। किन्तु येषु जनेषु पुण्यपापे एव न स्तः। केवलं लौकिकप्रयोजनाय, भोगाय, अधिकाराय, वित्ताय, भोगाय, अधिकाराय, वित्ताय, भोगाय सुन्दरं गृहमपेक्षितं, भोगपदार्थाः अपेक्षिताः, वित्तम् अपेक्षितं, कार्यानम् अपेक्षितं। यदि एतदेव पुरुषार्थः, यदि अयमेव पुरुषार्थ इति पुल्लिङ्गः, एतदेव इति न वक्तव्यं। यदि अयमेव पुरुषार्थः तर्हि वर्णव्यवस्थायां दोषः दृश्यते। अत एव वर्णव्यवस्थां निराकुर्मः इति न वदन्ति आधुनिकाः। वर्णव्यवस्थाम् एव पालयामः, किन्तु वर्णव्यवस्थायाः वास्तविक अर्थः यो यत् कर्तुं शक्नोति स तस्य वर्णः इति वर्णयन्ति। वर्णव्यवस्थायाः वर्णनमेव अन्यथा कृतं। यो यत् कर्तुं समर्थः, कर्तुम् इच्छति, कर्तुं समर्थः, स तस्य वर्णः। ओके, वर्णम् एवं निश्चित्य किं करोषि? भोगार्थमेव। धनं सम्पादयति, अधिकारं प्राप्नोति। अधिकारं, धनं, भोगं तदर्थं वर्णः नास्ति। वर्णस्तु धर्मार्थः। यदा धर्मपुरुषार्थः एव नष्टः, यदि भोगः एव प्रधानो अभूत्, देन् कर्म नास्ति, शास्त्रोक्तकर्मज्ञानं नास्ति। शास्त्रोक्तकर्म नास्ति, शास्त्रोक्तज्ञानं नास्ति। यदा उभयोरभावे वर्णव्यवस्थायां दोषाः दृश्यन्ते, तदा भारतदेशः कर्मभूमि इत्युक्ते वर्णव्यवस्था कर्मार्थमस्ति, धर्मार्थमस्ति। यदा धर्मे प्रीतिर्नास्ति, धर्मे आसक्तिर्नास्ति, तदे भोगे आसक्तिरस्ति, वैदेशिकपद्धतिरेव सम्यक् दृश्यते, समीचीना दृश्यते, साध्वी दृश्यते, समीचीना दृश्यते। समीचीना इज राइट, साध्वी इज गुड मीन्स बेटर। साध्वी दृश्यते, दट अलोन लुक्स बेटर। वर्ण विषये एव चर्चां कुर्वन्ति, पुरुषार्थ विषये चर्चा नास्ति। वर्णः पुरुषार्थं, धर्मार्थं वर्णः। यदि धर्मे रुचिर्नास्ति, आधुनिकं किमिच्छन्ति? उद्योगं कुर्मः, सम्पादनं कुर्मः, गृहम् अपेक्षितं, वाहनानि अपेक्षितानि, पत्नी, सन्तानं, भोगार्थं पदार्थाः। स आधुनिकविद्यार्थीन् पश्य, किमिच्छसि? किमर्थं पठसि? कालेज् किमर्थं गच्छसि? उद्योगार्थम्। उद्योगं किमर्थं? धनार्थं, भोगार्थं। तत्र धर्म एव नास्ति। विद्यार्थिदशायां नास्ति, अध्ययनकाले नास्ति। पूर्वकाले यदा आधुनिकविद्या आनीता ब्रिटिश् काले, विद्यालयाः आधुनिकविद्यालयाः अभूवन्। प्राचीनकाले प्राचीनविद्यालयाः आसन्, यत्र गुरुभक्तिः, मातापितृभक्तिः प्रधाना, श्रद्धाभक्तिः, सद्गुणाः प्रधानाः। तत्र महाभारतरामायणादिकमेव विशेषतया उपदिश्यते। तत्र धर्मोपदेशः एव प्रधानः। विद्यालयस्तु केवलम् अक्षरज्ञानं, किञ्चित् गणितज्ञानं,
अनन्तरं धर्मज्ञानमेव। अक्षरज्ञानं गणितज्ञानं धर्मज्ञानमेव। रामायणमहाभारतादयः उपदिश्यन्ते स्म विद्यालयेषु। किमर्थं? धर्म एव प्रधानः। श्रद्धा भक्ति सद्गुणाः सदाचाराः एतदेव प्रधानः। सदाचारार्थं धर्मार्थ एव विद्यालय, न केवलं गुरुकुलं। गुरुकुलात् अन्येपि विद्यालयाः आसन्, तत्र अन्येपि शूद्रादयोपि आगत्य शिक्षां प्राप्नुयुः पूर्वकाले, तथा आसन्। तत् धर्मपालेन लिखितग्रन्थे मयोक्तं खलु, धर्मपालेन ब्यूटिफुल् ट्री इति ग्रन्थः, सुन्दरवृक्षः इति ब्यूटिफुल् ट्री इति आङ्ग्लग्रन्थे धर्मपालेन लिखिते आङ्ग्लग्रन्थे अयं प्रतिपादितः। पूर्वकाले विद्यालयाः आसन्, तत्र सर्वे वर्णीयाः शूद्राः अपि आगत्य विद्यां प्राप्नुयुः। किन्तु तत्र ओके सर्वेषां विद्या आसीत्, किन्तु विषयं पश्य, पाठ्यांशं पश्य। पाठ्यांशं धर्मप्रधानः। अक्षरज्ञानं केवलं पठनाय, गणितज्ञानं केवलं सामान्य अरिथमेटिक् इत्यादिकम्। अरिथमेटिक् इति सामान्य गणितज्ञानम् अपेक्षितं, सर्वत्र अपेक्षितं खलु। गणनाय इत्यादिकं सर्वत्र अपेक्षितम्। अत एव किञ्चित् गणितम्, अनन्तरं किञ्चित् आरोग्यसूत्राणि, आयुर्वेदादिकं, किञ्चित् ज्योतिष्यज्ञानम्, अनन्तरं धर्मप्रधानः। धर्मः एव उपदेशः आसीत्। किन्तु येषु दिनेषु सर्वेषां विद्या इत्युक्ते केवलं वृत्तिप्रधानविद्या, धर्म नास्ति। धर्म उपदिश्यते कुत्रचिदपि पश्य, धर्म नोपदिश्यते। अదే वृत्तिविद्या। वृत्तिविद्यां दृष्ट्वा येषु जनाः वदन्ति केवलं ब्राह्मणार्थमेव विद्या। किमर्थम्? अस्माभिः वयं कुतो इंजिनियर् डाक्टर् वा न भवेम? पश्य। किन्तु पूर्वकाले वृत्तिविद्यार्थं विद्यालयाः नासन्। विद्यालयाः वृत्तिविद्यार्थं तु स्वपितुः सकाशात् शिक्ष्यते स्म। डैरेक्ट्लि प्राक्टिकल्, साक्षात् एव स्वपितुः सकाशात् अथवा अन्यस्य सकाशात् साक्षात् गत्वा शिक्ष्यते स्म। तत्र वृत्तिविद्यालयाः नासन्, केवलं धर्मविद्यालयाः एव। केवलं भाषाज्ञानं गणितज्ञानं धर्मः। येषु दिनेषु धर्मो नास्त्येव, केवलं वृत्तिविद्या एव। वृत्तिविद्यानन्तरं किमपि वृत्ति किमर्थं? धनार्थम्, अधिकारार्थं, भोगार्थं। पश्य, पूर्वकाले शूद्राणां विद्यावकाशः कुतो नासीत्, कुतो न दत्ता इति निन्दां कुर्वन्ति। सर्वत्र वृत्तेः निश्चये तदाचरणे तत्फलः। वृत्तिनिश्चयः तदाचरणं तत्फलम्। येषु त्रिषु अंशेषु धर्मो नास्ति। वृत्तिनिश्चयकाले धर्मानुगुण्येन वृत्तिः न निश्चिनोति, किन्तु रागद्वेषाभ्यां प्रेरितः वृत्तिं निश्चिनोति। एवं किल? धर्मानुगुण्येन न निश्चिनोति। तदाचरणकालेपि केवलं वित्तार्थम् उद्योगं करोति, न धर्मबुद्ध्या न करोति। फलमपि पुण्यार्थं न करोति। पूर्वकाले पुण्यं प्रधानमासीत्, धर्मः प्रधानः। धर्मानुगुण्येन यत् प्राप्यते तत् अर्थकामौ। अर्थकामत् धर्मानुगुण्येन अर्थकामौ। अत एव पूर्वकाले उच्यते धर्मप्रधानः, धर्मानुगुण्येन अर्थकामप्राप्तिः। अर्थकामौ एव न प्रधानौ। यदा अर्थकामौ प्रधानौ भवतः धर्मं त्यक्त्वा अथवा धर्मस्य विरुद्धमपि आचर्य अर्थकामौ प्राप्नोति। यदि अर्थकामौ एव प्रधानौ, धर्मविरुद्धमपि अर्थकामौ प्राप्नोति। येषु दिनेषु तदेव दृश्यते। केवलं अर्थकामार्थमेव विद्या, धर्मः नास्त्येव। अत एव एतत्कालीनाः जनाः आक्षिपन्ति, अहो वर्णव्यवस्था अत्यन्तदुष्टा, जनानां पीडाकरा, शोषणकरा, विनाशकरा, वञ्चनकरा, केवलं ब्राह्मणानां। किन्तु ब्राह्मणानामेव विशेषधर्मः अस्ति। त्यागः, वैराग्यं, शास्त्रनियमाः, कठोरनियमाः ब्राह्मणानामेव आसीत्। तर्हि यदि धर्मः अन्येषां पीडनाय, अन्येषां वञ्चनाय,
अन्येषां वित्तापहरणाय धर्मव्यवस्था वर्णव्यवस्था अस्ति चेत् ब्राह्मणानां कठोरनियमाः किमर्थं कुर्युः? अस्माकं एते एवमेव मन्यन्ते ब्राह्मणानां नियमः एव नास्ति, जन्ममात्रेण ब्राह्मणः पूज्यः, स धर्मं नाचरति, नियमाः न सन्ति, यत्किमपि न करोति, स धर्ममेव नाचरति, ब्राह्मणजन्ममात्रेण सर्वेपि तं पूजयेयुः, धनं च दद्युः, एवं मन्यन्ते। ते केवलम् उपविश्य आसने उच्चासने उपविश्य धनं गृह्णाति, सुखेन वसति, एवं मन्यन्ते। ब्राह्मण इत्युक्ते सुखेन वासः। अत एव किमपि आसने उपविश्य यत्किमपि मुखेन वदति तेन विशेषधनं प्राप्नोति। ಅಂದರೆ ಅಲ್ಪಪ್ರಯಾಸೇನೈವ ವಿಶೇಷಧನಂ ಪ್ರಾಪ್ನೋತಿ। ಏತದರ್ಥಮೇವ ಬ್ರಾಹ್ಮಣಾಃ ಅಲ್ಪಪ್ರಯಾಸೇನ ವಿಶೇಷಧನಂ ಯಥಾ ಪ್ರಾಪ್ನುಯುಃ ತಥಾ ಧರ್ಮಃ ಬ್ರಾಹ್ಮಣಾನಾಂ ಶೂದ್ರಾಣಾಂ ಅಧಿಕಶ್ರಮೇಣ ಅಲ್ಪಧನಂ ಪ್ರಾಪ್ತಿಃ। ಏವಂ ಸರ್ವಮಪಿ ಧನಪ್ರಾಪ್ತಿಃ ಭೋಗಪ್ರಾಪ್ತ್ಯರ್ಥಮೇವ। अधिकारः तेषामेव स्थाने, तेषां हस्ते अस्ति। ब्राह्मणक्षत्रियाणां हस्ते अधिकारः, शूद्राणाम् अधिकारो नास्ति, वित्तं नास्ति। एवं पश्य एवं कथम् आलोचनाम् अन्ते कथं विमर्शं कुर्वन्ति, कथं दोषप्रदर्शनं कुर्वन्ति। आदौ मुख्यलक्ष्यमेव नष्टं। धर्मार्थं वर्णव्यवस्था आसीत्, तत्र ब्राह्मणानामेव विशेषनियमाः आसन्, क्षत्रियाणामपि कथं विशेषनियमाः आसन्, कठोरनियमाः आसन् क्षत्रियाणामपि ब्राह्मणानामपि अनेके नियमाः आसन्, नियमबाहुल्यम् आसीत्। शूद्राणामेव नियमाल्पः, यत्किञ्चित् स पातुं शक्नोति, अशितुं शक्नोति, यत्र कुत्रापि गन्तुं शक्नोति, तस्य कर्मविषये विशेष आग्रहो नासीत्। सेवामात्रं करोति चेत् आहारविहारभोगादिषु तस्य विशेष अनुमतिरासीत्। तस्य नियमाः न्यूनाः, शूद्राणां कृते नियमाः न्यूनाः, अन्येषां कृते क्षत्रियाणां कृते विशेषनियमाः कठोरनियमाः आसन्। किमर्थं? धर्मार्थम्। अयं व्यवस्था नष्टा इत्युक्ते अन्यथा कृता, दुरुपयोगं कृत्वा अन्यथा कृता, केवलं भोगार्थं। यदा भोगार्थं जातं ते परस्परं स्पर्धन्ते, दे कम्पीट्। अत एव वर्णव्यवस्था धर्मार्थः अस्ति। ಇದು ವರ್ಣ ವ್ಯವಸ್ಥೆಯನ್ನು ಸರಿಯಾಗಿ ಅರ್ಥ ಮಾಡಿಕೊಳ್ಳದೆ ಯಾವ ಶಾಲೆಯಲ್ಲಿ ಹೇಳ್ತಾ ಇಲ್ಲ, ಯಾಕಂದರೆ ಅದೆಲ್ಲಿಯೂ ಮೂರ್ಖತ್ವವೇ ಬಂದುಬಿಟ್ಟಿತು. ನೆಗೆಟಿವ್, ಎಲ್ಲ ಕಡೆ ನೆಗೆಟಿವೇ. ವಿದ್ಯಾಲಯ ಕುತ್ರಚಿದಪಿ ಧರ್ಮಜ್ಞಾನಂ ನಾಸ್ತ್ಯೇವ, ಕುತ್ರ ಅಸ್ತಿ? ವಿದ್ಯಾಲಯ ಪ್ರವೇಶಕಾಲೆ, ಅಧ್ಯಯನಕಾಲೆ, ತತ್ ಉದ್ಯೋಗಪ್ರಾಪ್ತಿಕಾಲೆ, तदनुष्ठानकाले, अनुष्ठानात् फलरूपेण कुत्रापि धर्मः नास्त्येव। धर्म हैज़ बिकम पर्सनल हाबी। इंट्रेस्ट इद्दरे माड्को, मूडिद्दरे माड्को, इಲ್ಲದಿದ್ದರೆ ಬಿಡು ಅಷ್ಟೇ। ಇಟ್ ಇಸ್ ಜಸ್ಟ್ ಎ ಪರ್ಸನಲ್ ಲೈಕಿಂಗ್. ನಿಮಗೆ ಫಿಲ್ಮ್ ನೋಡೋದಿಷ್ಟ, ಪಿಕ್ನಿಕ್ ಹೋಗೋದಿಷ್ಟ, ಹೋಗೋ, ಇಲ್ಲದಿದ್ದರೆ ಬಿಡು ಅಷ್ಟೇ. ಇಟ್ಸ್ ಎ ಪರ್ಸನಲ್ ಚಾಯ್ಸ್, ಪರ್ಸನಲ್ ಮೂಡ್ ಆಯಿತು. ಹಾಬಿ ಅಂದರೆ ಅಷ್ಟೇ ಅಲ್ಲವೇ ಧರ್ಮ? ನಿಮಗೇನೋ ಮಂದಿರ ಹೋಗಬೇಕಾ, ನಿಮ್ಮ ಪರ್ಸನಲ್ ಹಾಬಿ, ಇಷ್ಟವಿದ್ದರೆ ಹೋಗಿ, ಇಲ್ಲದಿದ್ದರೆ ಬಿಡು ಏನಿದೆ? ಧರ್ಮ ಹಾಗೆ ಆಯ್ತಾ? ಈಸ್ ಭೋಗ ಚಾಯ್ಸ್, ಇಷ್ಟವಿದ್ದರೆ ಮಾಡು, ಇಲ್ಲದಿದ್ದರೆ ಬಿಡು, ಮೂಡಿದ್ದರೆ ಮಾಡ್ಕೋ, ಇಲ್ಲದಿದ್ದರೆ ಇಲ್ಲ. ಭೋಗ ಈಸ್ ಪ್ರಧಾನ. ಭೋಗ ಈಸ್ ಎ ಕಾಮನ್ ಚಾಯ್ಸ್ ಫಾರ್ ಎವ್ರಿಬಡಿ, ಕಾಮನ್ ಚಾಯ್ಸ್ ಕಂಪಲ್ಸರಿ ಫಾರ್ ಎವ್ರಿಬಡಿ. ಭೋಗ ಅಧಿಕಾರ ಈಸ್ ಎ ಕಾಮನ್ ಗೋಲ್ ಫಾರ್ ಆಲ್, ಸರ್ವೇಷಾಂ ಸಮಾನ ಲಕ್ಷ್ಯಂ, ಸಮಾನ ಪುರುಷಾರ್ಥಃ. ಅದು ಕಿಮುಚ್ಯತೆ ಅವಶ್ಯ ಪುರುಷಾರ್ಥಃ, ನಿಯತ ಪುರುಷಾರ್ಥಃ. ನಿಯತ ಇತ್ಯುಕ್ತೆ ಡೆಫಿನೆಟ್ ಪುರುಷಾರ್ಥಃ ಸರ್ವೇಷಾಂ. येषु दिनेषु दृश्यते खलु, येषु दिनेषु भोगः अर्थकामौ सामान्य, सर्वेषां सामान्य पुरुषार्थः, सर्वेषां नियत पुरुषार्थः. नियत इत्युक्ते अवश्यं भावी पुरुषार्थः. धर्मस्तु पर्सनल ಚಾಯ್ಸ್, ಪರ್ಸನಲ್ ಮೂಡ್, ಪರ್ಸನಲ್ ಹಾಬಿ. ಮೂಡಿದ್ದರೆ ಮಾಡ್ಕೋ, ಅದು ಎಷ್ಟು ಮಾಡಬೇಕೆನ್ನುವುದೇನಿಲ್ಲ.
ಪೂಜಾ ಅಂದರೆ ಏನು ಅಂದರೆ ಪರ್ಸನಲ್ ಫ್ಯಾನ್ಸಿ ಅಪ್ಪ, ಮೂಡಿದ್ದರೆ ಮಾಡ್ಕೊಳ್ತಾನೆ, ಇಲ್ಲದಿದ್ದರೆ ಬಿಡ್ತಾನೆ ಅಷ್ಟೇ. ಪಾರಾಯಣ ಅಂದರೆ ಸುಮ್ಮನೆ ಇಷ್ಟ ಇದ್ದರೆ ಮಾಡ್ಕೊಳ್ತಾನೆ, ಇಲ್ಲದಿದ್ದರೆ ಇಲ್ಲ ಅಷ್ಟೇ. ಆಯಿತಾ? ಹಾಗೆ ಆಯಿತಾ? ದಟ್ಸ್ ವಾಟ್ ಇಸ್ ಹ್ಯಾಪನಿಂಗ್. ಪೂರ್ವಕಾಲದಲ್ಲಿ ಧರ್ಮ ಸಾಮಾನ್ಯ ಪುರುಷಾರ್ಥ ಸರ್ವೇಷಾಂ, ಧರ್ಮೇ ಆಚರಿತೇಪಿ ಸರ್ವೇಷಾಂ ಅರ್ಥಕಾಮವು ಸಮಾನತೆಯ ನ ಪ್ರಾಪ್ಯತೆ. ಧರ್ಮೇ ಆಚರಿತೆ ಅಪಿ ಅರ್ಥಕಾಮವು ಸಮಾನತೆಯ ಸರ್ವೇಭ್ಯೋ ನ ಲಭ್ಯತೆ. ತದಪಿ ಪೂರ್ವಜನ್ಮ ಪುಣ್ಯಾನುಗುಣ್ಯೇನ ಅಸ್ಮಜ್ಜೀವನೆ ಪೂರ್ವಜನ್ಮ ಪುಣ್ಯ ಪಾಪಾನುಗುಣ್ಯೇನ ಏತಜ್ಜನ್ಮನಿ ಆಚರಿತ ಕರ್ಮಾನುಗುಣ್ಯೇನ ಧರ್ಮಾನುಗುಣ್ಯೇನ ಯತ್ ಪ್ರಾಪ್ಯತೆ ತದೇವ ವಿತ್ತಂ. ಯಲ್ಲಭತೆ ನಿಜ ಕರ್ಮೋಪಾತ್ತಂ ವಿತ್ತಂ ತೇನ ವಿನೋದಯ ಚಿತ್ತಂ ಇತಿ ಭಜಗೋವಿಂದಂ ಬ್ರೂತೆ. ಯಲ್ಲಭತೆ ನಿಜ ಕರ್ಮೋಪಾತ್ತಂ, ಕರ್ಮ ಇತ್ಯುಕ್ತೆ ಪೂರ್ವಕರ್ಮ, ಏತಜ್ಜನ್ಮನಿ ಆಚರ್ಯಮಾಣ ಧರ್ಮಶ್ಚ, ಸ್ವಧರ್ಮ ಪೂರ್ವಜನ್ಮ ಕರ್ಮ ಚ. ಏತರು ಉಭಯೋ ಫಲಭೂತೇನ ಯದ್ಯದ್ ಪ್ರಾಪ್ಯತೆ ತೇನೈವ ಆತ್ಮಾನಂ ಸಂತೋಷಯ. ಸಂತೋಷಯ ಇತ್ಯುಕ್ತೆ ಸಂತುಷ್ಟಿಂ ಪ್ರಾಪ್ನುಹಿ ತತೋಪಿ ಅಧಿಕಂ ಇಚ್ಛತಿ ಚೇತ್ ಧರ್ಮ ವಿರುದ್ಧಮೇವ ಆಚರತಿ. ಧರ್ಮಾರ್ಥಂ ವರ್ಣ ವ್ಯವಸ್ಥಾ ಕದಾ ಭವತಿ ಯದಿ ಧರ್ಮಃ ಏವ ಪ್ರಧಾನ ಪುರುಷಾರ್ಥಃ. ಯದಿ ಧರ್ಮಃ ಏವ ಪುರುಷಾರ್ಥೋ ನಾಸ್ತಿ ವರ್ಣವ್ಯವಸ್ಥಾಯಾಂ ಸರ್ವೇಪಿ ದೋಷಃ ಏವ ದೃಶ್ಯಂತೆ. ಕಳ್ಳನಿಗೆ ಪೊಲೀಸ್ ವ್ಯವಸ್ಥೆ ತಪ್ಪು ಕಂಡು ಬರಲ್ಲವ? ಎಲ್ಲರೂ ಮನೆ ಕಟ್ಟಿಕೊಳ್ಳುವುದಂತೆ, ಎಲ್ಲರೂ ತನ್ನ ಮನೆಯಲ್ಲೇ ಹಣ ಇಟ್ಕೊಳ್ಳುವುದಂತೆ, ಡೋರ್ ಮಾಡಿಕೊಳ್ಳುವುದಂತೆ, ದ್ವಾರಬಂಧಃ ದ್ವಾರಂ ಕರೋತಿ ತತ್ರಾಪಿ ಕಿಮುಚ್ಯತೆ ಅರ್ಗಳಂ ದದಾತಿ. ಅರ್ಗಳಂ ಅಂದರೆ ದಟ್ ಚಿಲುಕು. ಎಲ್ಲರೂ ಮನೆ ಇಟ್ಕೊಳ್ಳುವುದಂತೆ, ಅದಕ್ಕೆ ಬಾಗಿಲಿಟ್ಕೊಳ್ಳುವುದಂತೆ, ಬೋಲ್ಟ್ ಮಾಡಿಕೊಳ್ಳುವುದಂತೆ, ಒಳಗೆ ಬೀರೂನಲ್ಲಿ ಹಣ ಇಟ್ಕೊಳ್ಳುವುದಂತೆ. ಇದೆಲ್ಲ ಕಳ್ಳರಿಗೆ ಅನಿಸುತ್ತದೆ, ಎಲ್ಲ ಕೆಟ್ಟ ಬುದ್ಧಿ ಅನಿಸುತ್ತದೆ ಅಲ್ಲವೇ? ಇದೆಲ್ಲ ಭಯಂಕರ ಅನ್ಯಾಯ ವ್ಯವಸ್ಥೆ. ಏಕೆ? ನಮಗೆ ಕಳ್ಳತನಕ್ಕೆ ಅವಕಾಶವೇ ಇಲ್ಲ. ಇದೇನಪ್ಪ? ಹೋಲ್ ವ್ಯವಸ್ಥೆನೇ ರಾಂಗ್ ವ್ಯವಸ್ಥೆ. ಯಾರಾದರೂ ಇನ್ನೊಬ್ಬರು ಮನೆಗೆ ಹೋಗಿ ತಗೊಂಡು ಬಂದರೆ ಪೊಲೀಸ್ ಬಂದು ಅರೆಸ್ಟ್ ಮಾಡ್ತದಂತೆ. ಇದು ಏನು ವ್ಯವಸ್ಥಪ್ಪ? ಕಳ್ಳ ಕಂಪ್ಲೇಂಟ್ ಮಾಡಿದರೆ ಹೇಗಿರುತ್ತದೆ? ಅಸಲು ಹೋಲ್ ವ್ಯವಸ್ಥೆ ಈಸ್ ಇನ್ಹ್ಯೂಮನ್ ವ್ಯವಸ್ಥೆ, ಈಸ್ ಆ್ಯಂಟಿ ಕಳ್ಳ. ಕಳ್ಳ ಈಸ್ ಎ ಪ್ರೆಸ್ಟೀಜಿಯಸ್ ಉದ್ಯೋಗ, ಪ್ರೆಸ್ಟೀಜಿಯಸ್ ಲೈಫ್ ಅಲ್ಲವೇ? ಲಂಚ ತಗೊಳ್ಳುವುದು ಎಷ್ಟು ಕಾಮನ್ ಆಯಿತಂದರೆ, ಎಲ್ಲಿ ಲಂಚ ತಗೊಳ್ಳುವುದಕ್ಕಿಲ್ಲವೋ ಈ ಡಿಪಾರ್ಟ್ಮೆಂಟ್ವೇ ಈಸ್ ಎ ಕೆಟ್ಟ ಡಿಪಾರ್ಟ್ಮೆಂಟ್. ಇಲ್ಲಿ ಏನು ಲಂಚನೇ ಸಿಗಲ್ಲ. ಇದು ಏನಿದೆಲ್ಲ ನಾನ್ಸೆನ್ಸ್. ಹೀಗೆ ಗೌರ್ಮೆಂಟ್ ಮಾಡಿತ್ತು, ಒಂದು ಲಂಚಕ್ಕೆ ಅವಕಾಶವೇ ಇಲ್ಲ. ಹೇಳ್ತಾರಾ ಅಲ್ಲವಾ? ವೆನ್ ಲಂಚ ಇಸ್ ಬಿಕಮ್ ಎ ಕಾಮನ್ ಇನ್ಕಮ್, ಇಟ್ ಹ್ಯಾಸ್ ಬಿಕಮ್. ಉತ್ಕೋಚ ಗ್ರಹಣಂತೂ ಸಾಮಾನ್ಯ ಸಂಪಾದನಮಭೂತ್. ಉತ್ಕೋಚ ಗ್ರಹಣಂ ಸರ್ವಸಾಮಾನ್ಯ ಸಂಪಾದನಮಭೂತ್. ಸಂಪಾದನವತ್ ಉತ್ಕೋಚಮಪಿ ಉತ್ಕೋಚ ಗ್ರಹಣಮಪಿ ಸರ್ವಸಾಮಾನ್ಯ ನಿಯಮಃ. ತತ್ರ ನ ಕಶ್ಚನ ಬಿಭೇತಿ ಸಂಕೋಚಂ ಕರೋತಿ ಲಜ್ಜಾಮನುಭವತಿ. ಉತ್ಕೋಚಗ್ರಹಣೆ ನ ಲಜ್ಜಾಮನುಭವತಿ ನ ಬಿಭೇತಿ ನ ಸಂಕೋಚಂ ಕರೋತಿ ಪ್ರತ್ಯುತ ಗರ್ವಮನುಭವತಿ. ಅನ್ಯಸ್ಮೈ ಚ ಬ್ರೂತೆ ಏತತ್ ಪ್ರತಿಮಾಸಂ ಏತಾವನ್ಮೇ ವೇತನಂ ಪ್ರಾಪ್ಯತೆ, ಏತಾವತ್ ಮೇ ವೇತನಂ ಪ್ರಾಪ್ಯತೆ ತತೋಪಿ ಅಧಿಕಮಪಿ ಪ್ರಾಪ್ಯತೆ ಇತಿ ಬ್ರೂತೆ. ಅಧಿಕಂ ನಾಮ ಕಿಂ? ಉತ್ಕೋಚಃ. ಅಧಿಕಂ ನಾಮ ಉತ್ಕೋಚಃ. ಪೂರ್ವಕಾಲೇ ಅಧಿಕಂ ಕಿಂಚಿತ್ 10% ಅಥವಾ 10% ಆಸೀತ್. ಅನಂತರಕಾಲೇ 50% ಅಭೂತ್. येषु दिनेषु वेतनापेक्षया उत्कोचः एव आधिक्येन लभ्यते इति भाति अल्लवे. देन् धर्मः कुत्र? वर्णव्यवस्थायाः मूलं धर्मः. धर्म इत्युक्ते धर्मेणैव यद्यद् प्राप्यते धर्मेणैव. इदु तिಳ್ಕೊಂಡರೆ then you understand ಧರ್ಮ ವ್ಯವಸ್ಥೆ is beautiful. ಬೇಸಿಕ್ ಹೇಳಪ್ಪ, ಬೇಸಿಕ್ ಹೇಳಂದರೆ ಎಲ್ಲ ಮುಚ್ಚಿ ಮಾತಾಡ್ತಾ ಇದ್ದಾರೆ. ಬಿಕಾಸ್ ದೀಸ್ ಫೆಲೋಸ್ ಹ್ಯಾವ್ ಬಿಕಮ್ ಫೂಲ್ಸ್. ದೇ ಆರ್ ಟಾಕಿಂಗ್ ಲೈಕ್ ಕ್ರಿಶ್ಚಿಯನ್ ಮಿಷನರೀಸ್. ಹೋಲ್ ಇಂಡಿಯಾ ಇಸ್ ಬಿಕಮ್, ಐ ಆಮ್ ಸಾರಿ ಟು ಸೇ ಒಂದು ಹಾರ್ಶ್ ವರ್ಡ್ ಹೇಳಲ್ಲ, ವಿ ಹ್ಯಾವ್ ಬಿಕಮ್ ಇಡಿಯಟ್ಸ್. ಹೋಲ್ ಹಿಂದೂ ಸೊಸೈಟಿ ಹ್ಯಾಸ್ ಬಿಕಮ್ ಇಡಿಯಟ್ಸ್. we understand Hindu society varna vyavastha according to the interpretation of Christian missionaries and communists. Are we human beings or are we fools? I am talking everybody. If we all educated idiots, everybody talks the same thing.
ಸಿಂಪಲ್ ಥಿಂಗ್. ನಿಮಗೆ ಧರ್ಮ ವ್ಯವಸ್ಥೆ ವರ್ಣ ವ್ಯವಸ್ಥೆ ಬೇಡ ಅಂದರೆ ಬಿಟ್ಕೋ, ಐ ಆಮ್ ನಾಟ್ ಅಗೇನೆಸ್ಟ್ ಇಟ್. ವರ್ಣ ವ್ಯವಸ್ಥೆ ಬೇಡ ಅಂದರೆ, ಬಟ್ ಥಿಂಗ್ ಇಸ್ ವೈ ಮಿಸ್ಅಂಡರ್ಸ್ಟ್ಯಾಂಡ್ ಇಟ್. ವೈ ಅರ್ಲಿಯರ್ ಹೋಲ್ ಥೌಸಂಡ್ಸ್ ಆಫ್ ಇಯರ್ಸ್ ಆಫ್ ಹೋಲ್ ಇಂಡಿಯನ್ ಹಿಸ್ಟ್ರಿಯನ್ನೇ ಪ್ರಾಚೀನ ವ್ಯವಸ್ಥೆ ಎಲ್ಲ ದುಷ್ಟರು, ಪಾಪಾತ್ಮರು, ರಾಕ್ಷಸರು, ಈಗಿನ ಜನರೇ ನಾವು ಸಜ್ಜನರು ಎಂದು. ಇದೇನು ಬುದ್ಧಿಯಪ್ಪ, ಇದೇನು ಬುದ್ಧಿ? ಪ್ರಾಚೀನಾ ಸರ್ವೇಪಿ ಮೂರ್ಖಾ ದುಷ್ಟಾ ಪಾಪಾತ್ಮಾನ ಆಸನ್, ಆಧುನಿಕ ವ್ಯವಸ್ಥಾ ಏವ ಉತ್ತಮ ವ್ಯವಸ್ಥಾ, ವರ್ಣ ವ್ಯವಸ್ಥಾ ಏವ ಪಾಪಿಯಾನ್ ವ್ಯವಸ್ಥಾ, ಆಧುನಿಕ ವ್ಯವಸ್ಥಾ ಏವ ಉತ್ತಮ. ಪೂರ್ವಕಾಲ ಹೋಲ್ ಹಿಸ್ಟ್ರಿ, ಹೋಲ್ ಹಿಂದೂ ಸೊಸೈಟಿ ಇಟ್ ಸೆಲ್ಫ್ ಎಸ್ ಎ ನಾನ್ ಸೆನ್ಸ್ ಎಂದು ಹೇಳುವುದರಿಂದ ಇದೇನು ಬುದ್ಧಿಯಪ್ಪ? ದಿಸ್ ಈಸ್ ನಥಿಂಗ್ ಬಟ್ ಡೆಮನೈಸೇಷನ್. ದಿಸ್ ವಾಟ್ ಕ್ರಿಶ್ಚಿಯನ್ ಮಿಷನರೀಸ್ ಡಿಡ್. ಮಿಷನರಿ ಜನೈಃ ಕ್ರಿಸ್ತು ಪ್ರಚಾರಕಾಃ ವದೇತ್ ಅಥವಾ ಮಿಷನರಿ ವಾ ವದೇತ್. ಕ್ರಿಸ್ತು ಧರ್ಮಗುರುಃ ಇತಿ ಮೂರ್ಖಾನಾಂ ಟ್ರಾನ್ಸ್ಲೇಷನ್. ಅಸ್ಮತ್ ಸಂಸ್ಕೃತ ಭಾರತಿ ಸಂಸ್ಕೃತ ಪ್ರಚಾರಂ ಕರ್ತುಮಿಚ್ಛಯ ಕ್ರಿಸ್ತು ಧರ್ಮಗುರುಃ ಇತಿ ವದತಿ. ಕ್ರಿಸ್ತು ನ ಧರ್ಮೋ ಭವತಿ ತತ್ರ ಗುರುರಪಿ ನ ಭವತಿ. ಮಿಷನರಿ ಪ್ರಚಾರಕಪ್ಪ, ಈಸ್ ಎ ಕನ್ವರ್ಟ್. ಅವರಿಗೆ ಸುಮ್ಮನೆ ತಿರುಗಿ ತಿರುಗಿ ಏನು ಜನರನ್ನು ಮಾಡ್ತಾನೆ. ಈಸ್ ಎ ಪೊಲಿಟಿಕಲ್ ಆ್ಯಕ್ಟಿವಿಸ್ಟ್ ಅಷ್ಟೇ ಅವನು. ಅವರಿಗೆ ಧರ್ಮಗುರು ಎಂದು ಹೆಸರು. ಇದು ಸಂಸ್ಕೃತ ಭಾಷೆಯ ಅಬ್ಯೂಸ್ ಅಲ್ಲದಿದ್ದರೆ ಈ ಸಂಸ್ಕೃತ ಭಾರತೀಯವರಿಗೆ ಬುದ್ಧಿ ಇದೆ? ಈಗ ಸಂಸ್ಕೃತ ಭಾರತಿ ಪ್ರವಚನ ಕೇಳುತ್ತಿರ್ಬೋದು, ನನ್ನ ಮೇಲೆ ಸಿಟ್ಟು ಬರ್ತದೆ, ಅವರಿಗೆ ಬರಲಿ, ನನ್ನನ್ನು ಬೈದರೆ ಬೈಯಲಿ. ಅವರು ಮೂರ್ಖ ಬುದ್ಧಿ ನೋಡು ಮಾಡುತ್ತಿದ್ದು. ಅವರು ಹಿಂದೂ ಧರ್ಮ ನಾಶಕರಾಗಿ ಬಿಟ್ಟರು ಈ RSS ಫೆಲ್ಲೋಸ್. ವರ್ಣ ವ್ಯವಸ್ಥಾ ದ್ವೇಷಿ ಅಂದರೆ ಈಗ ಹಿಂದೂ ಧರ್ಮ ನಾಶಕ ಅಲ್ಲದಿದ್ದರೆ ಇನ್ನೇನು ಉಳಿಯುತ್ತದೆ? ಒಂದು ವರ್ಣ ವ್ಯವಸ್ಥಾ ಮಿಸ್ಅಂಡರ್ಸ್ಟ್ಯಾಂಡಿಂಗ್, ಡೆಮನೈಸೇಷನ್. ಈಗ ನೋಡಿ, ಕ್ರಿಶ್ಚಿಯನ್ ಮಿಷನರಿಯನ್ನು ಕ್ರಿಸ್ತು ಧರ್ಮಗುರು ಎಂದು ಪುಸ್ತಕದಲ್ಲಿ ಬರೆಯುತ್ತಾನೆ. ಮಿಷನರಿ ಜನಾಃ ಇತಿ ಬ್ರೂಹಿ ಅಥವಾ ಕ್ರಿಸ್ತು ಪ್ರಚಾರಕ. ಅದು ಪ್ರಚಾರಕ ಇತ್ಯಪಿ ನ ವಕ್ತವ್ಯಂ. ತೇಷಾಂ ಪ್ರಚಾರಃ ನ್ಯೂನಃ, ಸ್ವಮತ ಪ್ರವೇಶಃ ಪ್ರಧಾನಃ. ಇಟ್ ಈಸ್ ಅನ್ ಆ್ಯಕ್ಟಿವಿಸ್ಟ್ ಇತಿ ವಕ್ತವ್ಯಂ. ಸ್ವಮತ ಕಾರ್ಯಕರ್ತ ಅಷ್ಟೇ, ಕ್ರಿಸ್ತು ಕಾರ್ಯಕರ್ತ ಇತಿ ವಕ್ತವ್ಯಂ ಅಲ್ಲವೇ? ಸೊ ತೇ ಹಿಂದೂ ವರ್ಣ ವ್ಯವಸ್ಥಾಂ ದುಷ್ಟತೆಯ ಪ್ರಸ್ತುವಂತಿ, ಪ್ರೆಸೆಂಟ್ ನೆಗೆಟಿವ್ಲಿ, ಸದೋಷತೆಯ ಅನ್ಯಥಾ ಅಥವಾ ವಿಪರೀತಂ ಪ್ರಸ್ತುವಂತಿ. ಪ್ರಸ್ತೌತಿ ಪ್ರೆಸೆಂಟಿಂಗ್, ಪ್ರಸ್ತೌತಿ ಪ್ರಸ್ತುತಃ ಪ್ರಸ್ತುವಂತಿ, ಪ್ರಸ್ತುವಂತಿ ದೆ ಪ್ರೆಸೆಂಟ್ ನೆಗೆಟಿವ್ಲಿ. ತದೇವ ಅಸ್ಮತ್ ಜನಾಃ ವಿಶ್ವಸ್ಯಂತಿ. ಈ ಮೂರ್ಖ, ಫಸ್ಟ್ ಮೂರ್ಖ, ದೊಡ್ಡ ಮೂರ್ಖ ಇಸ್ RSS. See, they are doing some service and etc., unity, all that thing, okay, they are all doing good things. But when it comes to understanding Hinduism, ನಮ್ಮ ಚರಿತ್ರೆಯನ್ನು, ನಮ್ಮ ಇತಿಹಾಸವನ್ನು ಎಷ್ಟು ನಾಶ ಮಾಡಿದ್ದರೋ ಅದಕ್ಕಿಂತ ದೊಡ್ಡ ನಾಶನ, ಇನ್ಫ್ಯಾಕ್ಟ್ ದೇ ದೆಮ್ಸೆಲ್ಸ್ ಸೇ, ಈವನ್ ಚರಿತ್ರ ಪುಸ್ತಕ ಎಷ್ಟು ನಾಶ ಮಾಡಿದ್ದರೂ ವರ್ಣ ವ್ಯವಸ್ಥಾ ವಾಸ್ ಎಂದು ಒಪ್ಕೊಳ್ತಾರೆ, ಎಷ್ಟು ಮಾತ್ರ. RSS says there was no ವರ್ಣ ವ್ಯವಸ್ಥಾ. ನೋಡು, ಹೂ ಈಸ್ ಡಿಸ್ಟಾರ್ಟಿಂಗ್ ದ ಹಿಸ್ಟ್ರಿ ಮೋರ್, ಟೆಲ್ ಮಿ. ಇತಿಹಾಸಸ್ಯ ವಕ್ರೀಕರಣಂ, ಡಿಸ್ಟಾರ್ಷನ್ಗೆ ಏನು ಹೇಳ್ತಾರೆ ಸಂಸ್ಕೃತೆ? ವಕ್ರೀಕರಣಂ, ವಕ್ರತಾಪಾದನಂ, ಅನ್ಯಥಾಕರಣಂ. ಅನ್ಯಥಾಕರಣಂ ಅಂದರೆ ಪ್ರೆಸೆಂಟಿಂಗ್ ಇಟ್ ವಿಪರೀತತೆಯ ಕಿಮುಚ್ಯತೆ ತಸ್ಯ ವರ್ಣನಂ. ವೈಪರೀತ್ಯೇನ ವರ್ಣನಂ, ಪ್ರೆಸೆಂಟಿಂಗ್ ಇಟ್ ಅಪೋಸಿಟ್ಲಿ. ವೈತರೀಪ್ಯೇನ ವರ್ಣನಂ RSS ಮೂರ್ಖೈರೇವ ಕೃತಂ. ವರ್ಣ ವಿದ್ವೇಷಃ, ವರ್ಣ ನಿರಾಕರಣಂ. ನಿರಾಕರಣಂ ಇತ್ಯುಕ್ತೆ ಅಪಲಾಪಃ ಇತ್ಯುಕ್ತೆ ಡಿನೈಯಿಂಗ್ ಇಟ್ಸ್ ಆ್ಯಕ್ಚುಯಾಲಿಟಿ ಇಲ್ಲ ಎಂದು ಮಾತಾಡೋದು. ದೆನ್ ವರ್ಣ ವ್ಯವಸ್ಥೆ ಇಲ್ಲ ಅಂತ ಹೇಳಿದರೆ ಹೋಲ್ ಶಾಸ್ತ್ರಗಳು, ಆಲ್ ಪುಸ್ತಕ, ಆಲ್ ಪ್ರಾಚೀನ ಸಮಾಜ ಎಲ್ಲ ಕೆಟ್ಟವರೇ ಕಂಡು ಬರ್ತಾ ಇದ್ದಾರೆ. ಪ್ರಾಚೀನ ಪೀಠ, ಮಠ ಎಲ್ಲಗಳು, ಆಶ್ರಮಗಳು, ಕುಟುಂಬಗಳು, ಪೂಜಾರಿ ವ್ಯವಸ್ಥೆ, ಎವ್ರಿಥಿಂಗ್ ಲುಕ್ಸ್ ನೆಗೆಟಿವ್ ಓನ್ಲಿ, ವಿಕೆಡ್ ಓನ್ಲಿ. ದೆನ್ ವಾಟ್ ರಿಮೇನ್ಸ್? ಏನಪ್ಪ? ಯು ಹ್ಯಾವ್ ಎ ಮಾಪ್ ಅಂದರೆ ಏನು? ಮಾನದಂಡ. ಏತಾದೃಶ ಮಾನದಂಡ ಏನ ಸರ್ವೋಪಿ ಹಿಂದೂ ಧರ್ಮ ತುಚ್ಛಮೇವ ದೃಶ್ಯತೆ, ದುಷ್ಟ ಏವ ದೃಶ್ಯತೆ. ತಾದೃಶ ಮಾನದಂಡಂ ತೇ ಅವಲಂಬಂತೆ. ಅಂದರೆ ಫಸ್ಟ್ ದೇ ದೆಮ್ಸೆಲ್ವ್ಸ್ ಲಾಸ್ಟ್ ಹಿಂದೂಯಿಸಮ್ ಎಂದರ್ಥ. ಮೂರ್ಖಃ ಅಭೂವನ್ ಇತ್ಯರ್ಥ. ಈಗ ರೆಕಾರ್ಡ್ ಆಗ್ತಾ ಇದೆ, ಸರ್ವೇ ಜನಾಃ ಶೃಣ್ವಂತಿ.
वर्णव्यवस्थायाम् आदौ ते न जानन्ति अजानन्नपि द्वेषबुद्ध्या यद् वर्णितं तदेव गृहीत्वा तदेव मानदण्डं कृत्वा तदेव वास्तविकस्थितिः वास्तविकस्वरूपमिति मत्वा तदेव जनेषु प्रचारं कुर्वन्ति, वास्तविकहिन्दुशास्त्रान् निन्दन्ति। हिन्दुशास्त्राणि प्राचीनव्यवस्थां सर्वमपि निन्दन्ति अथवा वैपरीत्येन वर्णयन्ति। दे प्रेजेंट इट उल्टा। वैपरीत्येन मीन्स टोटली अपोजिट वे। अतएव वर्णव्यवस्थां कुत्सितव्यवस्थाम् इति वर्णयन्ति। कुत्सित बैड, कुत्सितां दुष्टाम् इति वर्णयन्ति। आदौ ಮೊದಲು ಬೇಸಿಕ್ ಇದ್ದನ್ನು ಇದ್ದ ಹಾಗೆ ತಿಳ್ಕೊ. ಯಾವದೇ ಯಯೇವಾಸ್ತಿ ತತ್ ಯಥಾವತ್ ವಿಜಾನೀಹಿ. ಅನಂತರಂ ತತ್ರ ದೋಷಾಃ ದೃಶ್ಯಂತೆ ಚೇತ್ ನೇಚ್ಛತಿ ಚೇತ್ ಪರಿತ್ಯಜ. ಕಿಂತು ತನ್ನಾಸ್ತಿ ಇತಿ ಅಪಲಾಪಃ. ತಸ್ಯ ನಿರಾಕರಣಮೇವ ಏನಪ್ಪ ಅದು? ವರ್ಣವ್ಯವಸ್ಥಾಯಾಃ ಪ್ರಧಾನವಿಷಯಸ್ತು ಧರ್ಮಃ. धर्मं परित्यज्य अर्थकामौ एव प्रधानं गृहीत्वा अर्थकामौ एव मुख्यौ गृहीत्वा मानदण्डः एव अन्यथा अभूत्. मानदण्डः, द मेजरिंग रॉड इट्सेल्फ बिकम डिफरेंट. मानदण्डमेव अन्यथा गृहीत्वा आदौ वर्णव्यवस्थाम् एव निन्दन्ति अथवा नासीदेव इति अपलपन्ति. ಇದು ಏನು ಬುದ್ಧಿಯಪ್ಪ? ಯಾರು ಹೇಳುವರೇ ಇಲ್ಲ. ಸಾಂಪ್ರದಾಯಿಕಾಃ ಕಿಂ ಕುರ್ವಂತಿ? ಸಾಂಪ್ರದಾಯಿಕರಿಗೆ ಉಪದೇಶಃ ಕರ್ತವ್ಯಃ. ವರ್ಣವ್ಯವಸ್ಥಾಯಾः उपदेशः पश्य, साम्प्रदायिकाः उपदेष्टुं कुतो न शक्नुवन्ति. पश्य, साम्प्रदायिकपण्डिताः वा प्रचारको वा सन्यासिनो वा पीठाधिपतयो वा किमर्थम् आधुनिकेभ्यः वर्णव्यवस्थायाः वास्तविकस्वरूपं निजस्वरूपं यथार्थस्वरूपं कुतो वर्णयितुं न शक्नुवन्ति? कुत इति चेत् आधुनिकाः यथा अवगच्छेयुः तथा ते न जानन्ति. आधुनिकानां बुद्धौ किमस्ति ते न जानन्ति. आधुनिकानाम् अन्यथा ग्रहणं विपरीतग्रहणं मिसअण्डर्स्टाण्डिङ्ग् किमस्ति, आधुनिकानां विपरीतग्रहणं किमस्ति इति न जानन्ति. अस्मत् व्यवस्थायाः मूलस्वरूपं किम्? ते कथम् अन्यथा गृहीताः? ते अन्यतं कथं तैः अन्यथा गृहीतम्? एतत् उभयोः तुलनया अवगम्यते तदा अत्र तेषाम् अन्यथा ग्रहणम् अभूत्, अत्र तेषां भ्रान्तिरस्ति, अस्मिन् विषये आधुनिकानां भ्रान्तिरस्ति. तत् भ्रान्तेः अपनयनपूर्वकं वास्तविकस्य ग्रहणं क्रियते, वास्तविकस्य ग्रहणं कार्यते. नो चेत् कथं शक्यते कर्तुं? First thing is they don't observe, they don't try to understand what are the misunderstandings of adhunikas, what are the misinterpretations. Anyatha vyakyanam, anyatha grahanam. Misunderstanding and misinterpretations. Anyatha vyakyanam, anyatha grahanam adhunikanam kim kim asti, kasmin vishaye asti. Yadi jnayate tad yathartam vaktum shakyate, upadeshtum shakyate. पूर्वकाले अर्थकामौ प्रधानौ नास्तां, धर्मः एव प्रधानः आसीत्. धर्मानुगुण्येन अर्थकामौ. सिंपल विषय. तदा सर्वेषां दृष्टिः कुत्र आसीत्? स्वधर्माचरणे एव दृष्टिः आसीत्. यो स्वधर्मम् आचरति तेषां प्रशंसा आसीत्. सर्वेषां वर्णानां, शूद्रेषु वा ब्राह्मणेषु वा क्षत्रियेषु वा वैश्येषु वा यो स्वधर्मम् आचरति तस्य प्रशंसा आसीत्. यो स्वधर्मं परित्यज्य अथवा धर्मं परित्यज्य धनं सम्पादयति, भोगे रतो भवति, तस्य निन्दा आसीत्. स्वधर्मं परित्यज्य यदा धनं सम्पादयति तस्य निन्दा आसीत्. सो अपि लज्जयैव करोति स्म, धैर्येण कर्तुम् अशक्तः आसीत्.
सी यो समय अभूत् किं किञ्चित् पञ्चनिमेषाः वा सी यो अधर्मेण धनं सम्पादयति पूर्वकाले बाल्यकाले अहम् अपश्यम् अधर्मेण धनं सम्पादयति अयम् अधर्मः इति स्वयं जानाति अत एव तत्र अयम् अधर्मः इति जानन् करोति कथं ज्ञायते अत्र कारणद्वयमस्ति लक्षणद्वयमस्ति एकम् अन्यः एतादृश अधर्मं करोति चेत् अन्यस्य निन्दां करोति तेन जानाति अयम् अधर्मः इति अयम् अधर्मः इति उत्कोचग्रहणम् अधर्मः इति जानाति तेन निन्दां करोति तदपि तद् आचरणकाले लज्जया गुप्ततया आचरति गूढतया आचरति बहिरङ्गं नाचरति गूढतया आचरति गुप्ततया आचरति सर्वेषां समक्षं नाचरति पुरतः नाचरति यदा जनाः न पश्यन्ति तदैव आचरति कुतः तत्र लज्जाम् अनुभवति यदि जनाः पश्येयुः अयम् अधर्मः इति मनसि जानाति एतद्वयं पूर्वकाले आसीत् येषु दिनेषु धर्मबुद्धिरेव नास्ति तस्मिन् विषये लज्जा एव नास्ति एतदेव गर्वम् अनुभवन्ति अल्लवे गर्वम् अनुभवन्ति तत्र दोषः एव नास्ति उत्कोचग्रहणं भोगग्रहणं सम्पादनम् अन्यवृत्तिग्रहणं स्वकीय जन्मतः प्राप्तां वृत्तिं परित्यज्य अन्यवृत्तेः स्वीकारे अधर्मं न पश्यति लज्जामपि न अनुभवति धैर्येण करोति आधुनिकब्राह्मणान् पश्य ते आधुनिकलौकिकविद्याम् इंजिनियरिङ्ग् आदिकं पठित्वा तत्र अन्यलौकिकवृत्तिषु रताः सन्ति ते स्वकीयपुत्रान् वेदाध्ययनार्थं गुरुकुलं प्रेषयन्ति यदा अत्र आयान्ति पृष्ठे सति किं करोति भवान् इत्युक्ते अहम् इंजिनियर् अपठम् उद्योगं करोमि तावदिति पुनः ब्रूते अहो मम मनसि आसीत् मम पितामहः वैदिकपण्डितः आसीत् पितापि आसीत् अहमेव लौकिकविद्यां पठित्वा लौकिकवृत्तौ रतोऽस्मि अवलम्बितोऽस्मि अहो मम मनसि गिल्ट् अनुभूयते ग्लानिरनुभूयते वयं तु वैदिकाः वैदिकपठने अत एव मम पुत्रं वेदाध्ययनाय प्रेषयामि इति तत्र पश्यति लौकिकविद्यां लौकिकवृत्तिम् अवलम्ब्यापि मनसि किमपि न्यूनतां मन्यते किमपि दोषं मन्यते कुतः धर्मं जानाति सः यद्यपि नाचरति किन्तु धर्मं जानाति एवं पूर्वकाले आसीत् अनन्तरकाले तदपि नष्टं यो यदिच्छति तत् करोति तत्र दोषमेव न पश्यति प्रत्युत तत्र गर्वम् अनुभवति एवं करोमि इति धर्मभावः नष्टः न केवलम् आचरणे आदर्शरूपेणापि प्रमाणरूपेणापि नष्टः आदर्शशब्दो संस्कृतेन अस्ति किन्तु आदर्शशब्दः दर्पणार्थे अस्ति आदर्शः इत्युक्ते संस्कृते दर्पणम् आदर्शः इत्युक्ते ऐडियल् इति यथा वदन्ति कन्नडभाषायाम् आदर्शमिति आदर्शमित्युक्ते प्रमाणभूतमेव प्रमाणमित्युक्ते ज्ञानाय ज्ञानसाधनं प्रमाणं किन्तु आचरणाय आदर्शः इति यत् कन्नडभाषायाम् उच्यते तस्मिन् अर्थेपि प्रमाणशब्दो अस्ति प्रमाणमित्युक्ते ऐडियल् प्रमाणमित्युक्ते मीन्स् आफ् नालेज् अत एव अयं धर्म एव प्रमाणमित्युक्ते आचरणीयं लक्ष्यम् आचरणीयम् इति आचरणीयप्रमाणम् आचरणाय प्रमाणम् इति ज्ञानमासीत् किन्तु आचरणं नष्टम् आचरणं त्यक्तं किन्तु मनसि अस्ति इदमेव आचरणीयम् इति अनन्तरकाले तदपि नष्टं यदेव आचरति तदेव सत्यं मन्यते तत्र धर्मज्ञानमपि धर्मप्रमाणमपि नष्टम् इदं समाजे दृश्यते इदं दृश्यते समाजे अत एव जनाः न जानन्त्येव ಒಬ್ಬನು ನನಗೆ ಬೈದ ಫೇಸ್ಬುಕ್ನಲ್ಲಿ ನಾನು ಹೇಳಿದ್ದೇನೆ ವರ್ಣ ಯಾರೋ ಕೇಳಿದರು ವರ್ಣ ಹೇಗಿದೆ ಅಂದರೆ ನಾವು ಜನ್ಮತಃ ಆಸೀತ್ ಇತ್ಯುಕ್ತೆ ಇವರ ಸನ್ಯಾಸಿ ಶೇಮ್ಲೆಸ್ ಫೆಲೋ ಯು ಡೋಂಟ್ ಇವನ್ ನೋ ವಾಟ್ ಈಸ್ ಹಿಂದೂಯಿಸಮ್ ಯು ಡೋಂಟ್ ನೋ ವಾಟ್ ಈಸ್ ಹಿಂದೂಯಿಸಮ್ ಯು ಆರ್ ಟಾಕಿಂಗ್ ಗುಣಕರ್ಮ ವಿಭಾಗಶಃ ದೆರ್ ವಾಸ್ ನೆವರ್ ವಾಸ್ ಆ್ಯಂಡ್ ದೆರ್ ನೆವರ್ ಈಸ್ ಇಟ್ ಈಸ್ ಆಲ್ ಬೈ ಚಾಯ್ಸ್ ನಾಟ್ ಬೈ ಬರ್ತ್
not by birth, not by Shastra's prescription. See, natu Shastra Agneya, natu Janmataha. Varna is by your choice. Natu Shastra Agnataha, natu Janmataha. You just don't know and you become sannyasi, you become a Swami, nannannu ಬೈಯುತ್ತಾನೆ. This is the fate of Hindus now. ಈಗ ಇನ್ನು ಮೇಲೆ all Manu has become now devil now. Vedas have become devil now. Devas, the whole history has become devil now. When all your ancestors have become devils now. Because everything is wrong now. Whole Hinduism is wrong now. Because now who will live as Hindus? Tell me. Hindus have become only name Hindu, all have become anti-Hindus now. ಓಕೆ ಅಪ್ಪ ಓಂ. ಈ ಪಾಯಿಂಟೇ ಇವತ್ತು ಮನುಸ್ಮೃತಿಯಲ್ಲಿ ಹೇಳ್ತೀನಿ. ಮನುಸ್ಮೃತಿ ಪಾಠ ಇದೆ ಇವತ್ತು ಸಂಡೇ. ಈಗ ವರ್ಣ ವ್ಯವಸ್ಥಾ ಬೇಸಿಸ್ ಏನಿಗೋ ಇದೆ ಹೇಳ್ತೀನಿ ಇವತ್ತು. ಅವ್ರು ಹೇಳ್ತಾರೆ, somebody asked me, Swamiji, how they are demonizing Brahmanas. So we want to learn Manus. Okay, I told we'll teach you whole Manus. So in the first chapter, Varnotpatti. That Varnotpatti topic ಇವತ್ತು ಹೇಳಬೇಕು. How Varnas are born. ಇದು ಇದೆ. ಕೆಲವು ಬೇರೆ ಇವೆ ನಿನಗೆ ಹೇಳಿದ್ದೀನಿ. ವರ್ಣೋತ್ಪತ್ತಿ ನಾಟ್ ಪೊಲಿಟಿಕಲ್ ರೀಸನ್, ನಾಟ್ ಸೋಷಲ್ ರೀಸನ್, ಕೇವಲ ಧರ್ಮ ಶಾಸ್ತ್ರ ಎಂದು ಹೇಳಿದ್ದೀನಲ್ಲ, ಅದು ಹೇಳ್ತೀನಿ. ಇದು ಇವತ್ತು ಹೇಳಿದ್ದು ಹೇಳ್ತೀನಿ. ಓಕೆ ಓಕೆ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಓಕೆ. ಸ್ವಾಮೀಜಿ, ಹಾಂ